श्रीपादुकासहस्रम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजाम् यदुपज्ञमशेषतः पृथिव्यां प्रथितो राघवपादुकाः प्रभावः वर्णस्तोमैर्वकुलसुमनो वासनामुद्वहन्ति आम्नायानां प्रकृतिमपरां संहितां दृष्टवन्तम् पादे नित्यप्रणिहितधियं पादुके रङ्गभर्तुः त्वन्नामानं मुनिमिह भजे त्वामहं स्तोतु कामः दिव्यस्थानात् त्वमिव जगतीं पादुके गागमाना पादन्यासं प्रथममनघात् भारती यत्र चक्रे योगक्षेमं सकलजगतां त्वय्यधीनं सजानन् वाचं दिव्यां दिशतु वसुधा श्रोत्रजन्मा मुनिर्मे नीचेऽपि हन्त मम मूर्धनि निर्विशेषम् तुङ्गेऽपि यन्निविशते निगमोत्तमाङ्गे प्राचेतसः प्रभृतिभिः प्रथमोपगीतम् स्तोष्यामि रङ्गपतिपादुकयोर्युगं तत् धत्ते मुकुन्दमणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समतां ममोक्तिः गङ्गाप्रवाहपतितस्य कियानिव स्यात् रथ्योदकस्य यमुना सलिलाद्विशेषः विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपतिविभ्रमपादुके त्वाम् व्यङ्क्तुं क्षमाः सदसती विगताभ्यसूयाः सन्तस्पृशन्तु सदयैर्हृदयैस्तुतिं ते अश्रद्दधानमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि मां मणिपादुके त्वम् देवः प्रमाणमिह रङ्गपतिस्तथा त्वे तस्यैव देवि पदपङ्कजयोर्यथा त्वम् यदाधारं विश्वं गतिरपि जयस्तस्य परमा तमप्येकादत्से दिशसि च गतिं तस्य रुचिराम् कथं सा कंसारे रुद्रुहिणहर दुर्बोधमहिमा कवीनां क्षुद्राणां त्वमसि मणिपादुस्तुतिपदम् श्रुतप्रज्ञासम्पन्महितमहिमानः कति कति स्तुवन्ति त्वां सन्तः श्रुतिकुहरकण्डूहरगिरः अहं त्वल्पस्तद्वद्यदिह बहुजल्पामि तदपि त्वदायत्तं रङ्गक्षितिरमणपादावनिविदुः यदेशस्तौमि त्वां त्रियुगचरणत्रायिनि ततः महिम्नः काहानिस्तव मम तु सम्पन्निरवधिः शुनालीढाकामं भवतु सुरसिन्धुर्भगवती तदेषा किं भूता स तु सपदि सन्तापरहितः मितप्रेक्षालाभक्षणपरिणमत्पञ्चशपदा मदुक्तिस्त्वय्येषा महितकविसम्रम्भविषये न कस्येयं हास्या हरिचरणधात्रिक्षितितले मुहुर्वात्याधूते मुखपवन विस्फूर्जितमिव निस्सन्देहनिजापकर्षविषयोत्कर्षोऽपि हर्षोदय प्रत्यूढक्रमभक्तिवैभव भवद्वैयाहत्यवाचालितः रङ्गाधीशपदत्रवर्णनकृतारम्भैर्निकुम्भैर्गिराम्
नर्मास्वादिषु वेङ्कटेश्वर कविर्नासीरमासीदती रङ्गक्ष्मापतिरत्नपादु भवतीं तुष्टुशतो मे जवात् जृम्भन्तां भवतीयसिञ्चितसुधा सन्दोहसन्देहदाः श्लाघागूर्णितचन्द्रशेखरजटा जङ्गालगङ्गापयः त्रासादेशविशृङ्खलप्रसरनोत्सिक्ताः स्वयं सूक्तयः हिमवन्नलसेतुमध्यभाजां भरताभ्यर्चितपादुकावतंसः अतपोधनधर्मतः कवीनाम् अखिलेष्वस्मि मनोरथेष्वबाह्यः अनिदं प्रथमस्य शब्दराशेः अपदं रङ्गधुरीन पादुके त्वाम् गतभीतिरभिष्टुवन्मिमोहात् परिहासेन विनोदयामि नाथम् वृत्तिभिर्बहुविधाभिराश्रिता वेङ्कटेश्वर कवे सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीं निषेवताम् अपारकरुणाम्बुधेस्तव खलु प्रसादादकम् विधातुमपि शक्नुयां शतसहस्रिकां संहिताम् तथापि हरिपादुके तव गुणौगलेशस्थितेः उदाहृतिरियं भवेदिति मितापि युक्ता स्तुतिः अनुकृतनिजनादां सूक्तिमापादयन्ती मनसि वचसि च त्वं सावधाना मम स्याः निशमयति यथासौ निद्रया दूरमुक्तः परिषदि सह लक्ष्म्या पादुके रङ्गनाथः त्वयि विहिता स्तुतिरेषा पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिव नाकिनां शिरसि इति श्रीपादुकासहस्रे प्रस्तावपद्धतिः प्रथमा।